सर्वेभ्यः अष्टाध्यायी पारायणाभ्यासः इति इमं प्रकल्पं प्रति स्वागतं व्याहरामि। येनाक्षरतमां नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरपुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ये वक्तुमिच्छन्ति can you raise it? Can I read, Prabhuji? हेमा Madhya? भगिनी Hemalata Srinivasan. भगिनी Can you श्रूयते make it font little bigger? Yeah. Yeah. Is it visible? Yeah, it is visible. अतः पाणिनीय सूत्र पाठे चतुर्थाध्याये 4.3.1 युष्मदस्मदोर अन्यतरस्यां पञ्च तस्मिन्नि च युष्माकास्माकौ तस्मिन्नणि च तस्मिन् तस्मिन्नणि च नणि च yeah तस्मिन् नणि च युष्माकास्माकौ अस्माकौ तव कममका तव कममकावेकवचने तव कममकौ एकवचने अर्धाद्यत पर अवर अदम उत्तम पूर्वाच्च दिक्पूर्व पूर्वपदा टञ्च raise it, no? I can't see below. Yeah. दिक्पूर्वपदा टञ्च ग्रामजनपदै कदेशादण्टन्यौ notice. Yeah. Correct. Yeah, तन्यौ मध्याह्नः असाम्प्रतिके द्वीपादनु समुद्रं यन् कालाटन् श्राद्धे शरदः विभाषा रोगातपयोः निशाप्रदोषाभ्यां च श्वस्तुक् च सन्धिवेलादि ऋतु नक्षत्रेभ्यः अण् प्रावृषयण्यः वर्षाभ्यष्टक् छन्दसि I can't see Prabhuji. Yeah. छन्दसि टन् वसन्ताच्च हेमन्ताच्च सर्वत्राञ्च Alamanam. Enough. तलोपश्च. Okay. Okay, I think you can continue. I can continue, no? 40 Yeah. 40 sutras. You can 40 sutras I can do, no? Okay. सायं चिरं प्राणे प्रगे अव्ययेभ्यः ट्यूट्युलौ तुच्च विभाषा पूर्वाहणपराहणाभ्यां तत्र जातः प्रावृषषट् संख्यायां चरदो उन् अपराण आर्द्रा मूलप्रदोष अवस्करात् उन् पतः पन्त च अमावास्याया वा अनन्यौ च श्रविष्टा अण्यौ च अणयौ च श्रविष्टा फल्गुन. Yeah, you're audible. Yeah, 31 sutra.
31st. Yeah, 31st, yeah. Acha, I said. Acha. Then Sindhvapakarabhyam kan ananyaucha Shravish. It's a big one, 1 minute. Shravishta, Falguni, Anuradha, Swati, Nishya, Punarvasu, all the stars. Punarvasu, Hasta, Vishaka, Ashada, Bahulat, look. Stananta Goshala, Karashalascha, Vatsa, Shala, Vatsashala, Abhijit, Ashwayuk, Shatabishajah va Nakshatrebhyo Bahulam. Yeah, yeah. Kritalabda Krita Kushalaha Rayabhavaha Upajanupakarno Paniveshtak Sambhute Koshandan Kalat Sadhu Pushpyat Pachyamaneshu Pushyat Pashyamaneshu. Can you raise it? आलम्बग्नि Yeah. धन्यवाद. ಧನ್ಯವಾದ. भरणीश्वरी भगिनी. नमस्ते महोदय. नमस्कारः. सम्भूते कोशान्तै कालात् साधु पच्यमानेषु उक्ते च आश्वयुज्य ग्रीष्मवसन्तादन्यतरस्यां देयमृणे कलाप्यक्ष्वतयवभूषाद् ग्रीष्मावरसमाद् संवत्सराग्राहाय निव्यां टैञ्च व्याहरति मृहः तदस्य सोढं तत्र भवः दिहादिभ्यो यत् शरीरावयवाच्छ तृतीकुक्षिकलशिवस्त्यस्त्यर्हर्डै ग्रीवाभ्योञ्च गम्भीराण्यः अव्ययीभावाच्च अन्तः पूर्वपदाट्टै ग्रामात् पर्यनुपूर्वात् जिह्वामूलाङ्गुलेश्च चः वर्गान्ताच्च अशब्दे यत्कावन्यतरस्यां कर्णललाटात् कनलङ्कारे तस्य व्याख्यान इति च व्याख्यातव्यनाम्नः बह्वच वचोन्तोधाटै कृतीयज्ञेभ्यश्च अत्याद्येष्वे वर्षः पौरोडाशपुरोडाशात्ष्टन् छन्दसो यधनौ तृच्छदृक् न कृप्रधमाद्वरपुरश् एकं क्षणं. There द्व्यजृद् ब्राह्मणर् प्रथमाध्वर द्रजित् द्व्यजृद् द्व्यजित् व्रजृत् ब्राह्मणर्क् प्रथम दृझक् ब्राह्मणर्क् चरणमाख्याताटक आमाख्याताटक नाम चरणनामाख्याताटक one second, shall I read? Sure. Trijru Brahmanar Puracharanya Namakyatatak
अनृ अनृगयनादिभ्यः तत आगतः टहायस्तानेभ्यः शुण्डिकादिभ्योऽन् विद्ययोनिसम्बन्धेभ्यो उण् ऋदष्टङ् पितृयच्छ गोत्राधङ्कवत् हेतुमनुष्येभ्योऽन्यतरस्यां रूप्यः मयच्च प्रभवति विधुरान्ययः तद्गच्छति पदिधूतयोः भगिनि धन्यवाद सुजाता भगिनि। नमस्ते महोदय। नमस्कारः। 81 तः खलु? हेतुमनुष्येभ्योऽन्यतरस्यां रूप्यः मयच्च प्रभवति विदूरान्यः तद्गच्छति पथिदूतयोः अभिनिष्क्रामति द्वारम् अधिकृत्य कृते घ्रन्ते शिशुक्रन्दयमसभद्वन्द्वेन्द्रजननादिभ्यश्च सोऽस्य निवासः। उपरि करोतु महोदय। अभिजनश्च आयुधजीविभ्यश्च पर्वते षण्डिकादिभ्योऽन्यः सिन्धुतक्षशिलादिभ्योऽणयौ तूदीशलातुरवर्मतीकूचवाराढ्ढक्छण्ढय्यकः भक्तिः अचित्ताददेश कालाट्ठक महाराजाट्ठै। अग्रे एकं 'वासुदेवार्जुनाभ्यां वुन् गोत्रक्षत्रियाख्येभ्यो बहुलं वुञ् जनपदिनां जनपदवत् सर्वं जनपदेन समानशब्दानां बहुवचने तेन प्रोक्तं तित्तिरिवरतन्तु खण्डिकोखाच्छण कौशिकाभ्यां ऋषिभ्यान्निनिः कलापि वैशम्पायनान्ते वासिभ्यश्च पुराणप्रोक्तेषु ब्राह्मणकल्पेषु शौनकादिभ्यश्छन्दसि कठचरकाल्लुक कलापिनोन् छगलिनोढिनुक् पाराशर्यशिलालिभ्यां भिक्षुनटसूत्रयोः कृशाश्वादिनिः तेनैकधिक तसिश्च उरसो यच्च उपज्ञाते कृते ग्रन्थे संज्ञायां कुलालादिभ्यो मुञ् क्षुद्राभ्रमरवटरपादैं तस्येदं रथाद्यत् पत्रपूर्वादैं। धन्यवादः। श्यामला भगिनी। श्यामला राजीव। नमस्ते महोदय। नमस्ते। रथाद्यत् पत्रपूर्वादैं पत्राद्वर्युपरिषदश्च हलसीराठक् द्वन्द्वावुन् वैरमैथुनिकयोः गोत्रचरणाद्विन् संघाङ्कलक्षणेष्वनिनां मण् शाकलाद्वा छन्दो गौक्थिक
कबहु बहुवचने बहुवचनटायः न न दण्डमाणवान्ते वासिषु रै रैवतिकादिभ्यश्चः कौपिं कौपिञ्ज कौपिञ्जलहास्ति हास्तिपदादण आथ आथर्वणि तस्ये कलोपश्च तस्य विकारः अवयवे वा अवयवे च प्राणयोषधि वृक्षेभ्यः बिल्वादिभ्योन् कोपदाच्च त्रपुज त्रपुज त्रपुजन त्रपुजतुनो त्रपुजनतोषुक ओरन् अनुदात्तादेश्च पलाशादिभ्यो वा शम्याष्टलं भाषायां भक्षायाच्छादनयोः नित्यं वृद्धशरादिभ्यः गोश्च पुरीषे पृष्ठाच्च संज्ञायां कन् व्रीहे पुरोडाशे असंज्ञायां तिलयावाभ्यां द्वयच्च छन्दसि नोत्वद्वन्द्वर्ध बलि बिल्वात् न श्रूयते महोदय नोत्वद्वर्ध नोत्वद्वर्ध बिल्वात् कालादिभ्योन् जातु न दृश्यते जातरूपेभ्यः परिमाणे प्राणिरजतादिभ्योन् नितश्च तप्तप्रत्ययात् क्रीतवत् परिमाणात् उष्ट्राद्भुन् उमोर्नयोर्वा एण्याढै गोपयसोर्यत् द्रोश्च माने वयः फले लुक् लक्षादिभ्योन् जम्बा वा लुप् च हरितक्यादिभ्यश्च कंसीय परश्चव्ययोर्यौ लुक् च युष्मद् हेमन्तात् सम्भूते ग्रामात् हेतुतेन स्यात् न दृश्यते ओके युष्मद् हेमन्तात् सम्भूते ग्रामात् हेतुतेन स्यात् पलाशादिभ्यो द्रोहोश्चाटौ इति पाणिनीय सूत्रपाठे चतुर्थाध्याये तृतीयपादः। धन्यवादः महोदय। किञ्चित् ध्वनि वर्धयतु, न श्रूयते। एवं वा? Am I audible now? हा, इदानीं सम्यक्। आम्, हेतल भट्ट। धन्यवादः।
नमस्कारः। नमस्कारः। अथ पाणिनीयसूत्रपाठे चतुर्थाध्याये तृतीयः पादः। युष्मदस्मदोरन्यतरस्यां खञ् च तस्मिन्नणि च युष्माकास्माकौ तव तवकममकावेकवचने अर्धाद्यत परा परावरादमोत्तमपूर्वाच्च दिक्पूर्वपदार्थै च ग्रामजनपदैकदेशाद्दैढ्यौ मध्याह्नमः असाम्प्रतिके द्विपादनुसमुद्रयञ कालाढ्ठञ श्राद्धे शरदः विपाशारोगातपयोः निशाप्रदोषाभ्यां च स्वसस्तुट् च सन्धिवेलाधृतु नक्षत्रेभ्योऽर्णा प्रावृष्ण्यः वर्षाभ्यष्टक एकं क्षणं भगिनि। प्रावृष्ण्यः प्रावृषेण्यः। प्रावृषेण्यः वर्षाभ्यष्टक छन्दसि ढञि वसन्ताच्च हेमन्ताच्च सर्वत्राण्यच्च तलोपश्च सायं चिरं प्राणहे प्रगे व्ययेभ्यष्ट्युलौ तुट् विभाषा पूर्वाण्हा पराण्हाभ्यां तत्र जातः प्रावुषष्ठप संज्ञायां शरदो वै पूर्वाण्हा पराण्हाद्रामूलप्रदोषावस्करात् भुन् पथः पन्थ च अमावास्याया वा अच सिन्ध्वपकराभ्यां कन् अणयों च श्रविष्ठा फल्गुन्यनुराधा स्वातितिष्य पुनर्वसु हस्तविशाखा षाढा बहुलाल्लुक स्थानान्त गोशाला खरशाला च वस्साला बीजिदश्वयुक् शतभिषजो वा नक्षत्रेभ्यो बहुलं कृतलब्धकृतकुशलाः प्रायभवः उपजानुपकर्णोपनिवेष्टक सम्भूते कोशा। धन्यवादः। सुब्बराव महोदय। नमस्कार महोदय। नमस्कारः। कोषाढै कालात् साधु पुष्प्यत् पच्यमानेषु उक्ते च आश्वयुज्या वुन् ग्रीष्मवसन्तादन्यतरस्यां देयं ऋणे कलाप्य श्वत्तयवभुसाद्वन् ग्रीष्मावरसमाद्वन् स्क्रीन ओपन करना सर। ग्रीष्मवर समाद्वन् संवत्सरा ग्रहायणीभ्यां टञ्च व्याहरिति मृगः तदस्य सोढं तत्र भवः दिगादिभ्यो यत् शरीरावयवाच्च शिवस्तस्य हेठै ग्रीवाभ्योञ्च गम्भीरायः अव्ययी भावाच्च अन्तःपूर्वपदाट्टन् ग्रामात् पर्यनुपूर्वात् जिह्वा
जिह्वामूलाङ्गुलैश्च वर्गान्ताच्च अशब्दे यत्कावन्यतरस्याम् कर्णललाटात् कनलङ्कारे तस्य तस्य तस् तस्य तस्य व्याख्यान तस्य व्याख्यान इति च व्याख्यातव्यनाम्नः बह्वचोन्तोदात्ताट्टन् क्रतुयज्ञेभ्यश्च अध्यायेष्वे वर्षेः पौरोडाशपुरोडाशात्ष्ठन् छन्दसो यदनौ द्व्यजृत् ब्राह्मणर्क प्रथमाध्वर पुरश्वरन नामख्याताट्टक अण्ड्रुगयनादिभ्यः तत आगतः टगायस्तानिभ्यः षण्डिकादिभ्योऽण्णो विद्यायोनिसम्बन्धेभ्यो गुण् ऋतष्टन् पितुर्यच्च गोत्रादङ्कवत् हेतु मनुष्योऽभ्योऽन्यतरस्यां रूप्यः मयच्च नमस्कारः महोदय देवव्रत Yes, Mahodaya, Ram Ram. Hmm. Mahodaya, memory is still 21 sutras. Mayaccha prabhavati Will viduranyah. you start from, will you tell those 20 or will you continue from here? I'll tell those, Mahodaya. Then you can. Okay, Mahodaya. अथ चतुर्थाध्याये तृतीयः पादः युष्मदस्मदोरन्यतरस्यां कञ्च तस्मिन् च युष्माकास्माको तवकममकावेकवचने अर्धात्यत् परावनुधात्तमोत्तमपूर्वाच्च दिक्पूर्वपदार्थञ्च ग्रामजनपदेकदेशादण्ठन्यौ मध्याह्नः असाम्प्रतिके द्वीपादनुसमुद्रं यन् कालाटन्य श्राद्धे शरदः विभाषा पूर्वाह्नापराह्नाभ्याम् विभाषारोगातपयोः निशाप्रदोषाभ्याम् च श्वसस्तुट् सन्धिवेला ऋतुनक्षत्रेभ्यो प्रावृष एण्यः वर्षाभ्यष्टक छन्दसि ठन्य वसन्ताच्च हेमन्ताच्च. Well memorized, but you have to practice. Okay, Madhya. धन्यवादः. धन्यवादः. Pitra Shrikant. Namaskar, Madhya. Shall I continue from 81? Yes. हेतु मनुष्येभ्योऽन्यतरस्यां रूप्यः मयच्च प्रभवति विदूरान्यः तद्गच्छति पथि दूतयोः अभिनिष्क्रामति द्वारम् अधिकृत्य कृते ग्रन्थे शिशुक्रन्दस्
यमसबद्वन्द्वेन्द्रजननादिभ्यश्च सोऽनिवासः अभिजनश्च आयुधजीविभ्यश्च पर्वते चण्डिकादिभ्योऽन्यः सिन्धुतक्षशिलादिभ्योऽनन्यौ तूदीशलातुरवर्मती कूचवाराड्डक्षण्ठै यकः भक्तिः अचित्ताददेशकालाट्ठक् महाराजाट्ठै वासुदेवार्जुनाभ्यां मुन् गोत्रक्षत्रियाख्येभ्यो बहुलं मुञ् जनपदीनां जनपदवत् सर्वं जनपदेन समानशब्दानां बहुवचने तेन प्रोक्तम् तित्तिरिवरतन्तु खण्डिकोक्काच्छल काश्यपकौशिकाभ्यां ऋषिभ्यान्निः कलापि वैशम्पायनान्ते वासिभ्यश्च पुराणप्रोक्तेषु ब्राह्मणकल्पेषु शौनकादिभ्यश्छन्दसि खठचरकाल्लुक् कलापिनोन् चगलिनोढिनुक् पाराशर्यशिलालिभ्यां भिक्षुनटसूत्रयोः कर्मन्दकृशाश्वादिनिः तेनैकदिक् तसिश्च उरसो यच्च उपजाते कृते ग्रन्थे संज्ञायां कुलालादिभ्यो मुञ् क्षुद्रा भ्रमरवटरपादपादञ् तस्येदं रथाद्यत् पत्रपूर्वाधञ् पत्राद्वर्युपरिषदश्च हलसीराट्ठक् द्वन्द्वाद्वुन् वैरमैथुनिकयोः गोत्रचरणाद्वुञ् संगाङ्कलक्षणेष्वन्यनिनामन् शाकलाद्वा धन्यवादः Raghavendra Mother. Namaste, You can tell from 121. रथाद्यत् पत्रपूर्वादन् पत्राध्वर्युपरिषदश्च हलसीराट्ठक् द्वन्द्वाद्वुन् वैरमैथुनिकयोः गोत्राचरणाद्वुन् संघाङ्कलक्षणेष्वन्यनिञामन् शाकलाद्वा छन्दो गौतिक्ययाज्ञिक बह्वृचनटान्यः न दण्डमाणवान्ते वासिषु रैवतिकादिभ्यश्च कौपिञ्जलहास्तिपदादन् आथर्वणिकस्येकलोपश्च तस्य विकारः अवयवे च प्राण्योषधिवृक्षेभ्यः बिल्वादिभ्योन् कोपधाच्च क्रपुजनोऽशुक् ओरण् अनुदात्तादेश्च पलाशादिभ्यो वा शम्याश्लञ् मयड्वैतयोर्भाषायामभक्ष्याच्छादनयोः नित्यं How much have you memorized? Memorized up to 60. Then in between few from 120 to whichever was easy, so I started with that. Okay. I will ask in the next class. Padmavati. You can tell from 141. 141. पलाशादिभ्यो वा शम्यश्लै मयड्वैतयोर्भाषायामभक्ष्याच्छादनयोः नित्यं वृद्धशरादिभ्यः
पुरीशे पिष्टाच संज्ञायां कन् व्रीहे पुरोडाशे असंज्ञायां तिलयवाभ्यां व्यच्छन्दसि नो नोत्वर्द्रे बिल्वात् तलादिभ्यो नोत्वर्द्र बिल्वात् नोत्वर्द्र बिल्वात् नोत्वर्द्र बिल्वात् तलादिभ्यो नो जातुरूपेभ्यः परिमाणे ने प्राणिरजतादिभ्योन् नितश्च तत्प्रत्ययात् क्रीतवत् परिमाणात् तु उष्ट्रादुमि उमोर्नयोर्वा एण्याढै गोपयासोर्यत् द्रोश्च माने वयः फले लुक् प्लक्षादिभ्योन् जम्वा वा लुप् च हरितक्यादिभ्यश्च कंसीय परशव्ययोर्यञोर्लुक् युष्मत् हेमन्ता सम्भूते ग्रामात् हेतु तेन रथात् पलाशादिभ्यो द्रोश्चाष्टौ इति पाणिनीयसूत्रपाठे चतुर्थाध्याये तृतीयः पादः। धन्यवादः। धन्यवादः। अनुराधा भगिनी। Namaskar Acharya. Namaskar. You can also tell from 141. 141. पलाशादिभ्यो वा शम्याष्टलै मयङ्वेतयोर्भाषायां भक्षाच्छाद मय्यड्वैतयोर्भाषायां भक्षाच्छादनयोः नित्यं वृद्धशरादिभ्यः गोश्च पुरीशे पिष्टाच्च संज्ञायां कन् व्रीहे पुरोडाशे असंज्ञायां तिलयवाभ्याम् उपरि करोतु आचार्य। व्यचः छन्दसि नोत्तद्वर्ध्र बिल्वात् तालादिभ्योन् जातरूपेभ्यः परिमाणे प्राणिरजतादिभ्यो इतश्च तत्प्रत्ययात् क्रीतवत् परिमाणात् उष्ट्राद्वि उमोर्नयोर्वा एण्याढै गोपयसोर्यत् द्रोश्च माने वयः फले लुक् प्लक्षादिभ्योन् जम्वा वा हरितक्यादिभ्यश्च You missed one sutra. लुप् च हरितक्यादिभ्यश्च कंसीय परश this I am not able to see properly. Now? No, I will see. कंसीय परशव्ययोर्यञोर्लुक् च ययौ लुक् च कंसीय परशव्ययोर्ययौ लुक् च युष्मद् हेमन्तात् सम्भूते ग्रामाद् हेतु तेन रथात् पलाशादिभ्यो द्रोश्चाष्टौ इति पाणिनीय सूत्रपाठे चतुर्थाध्याये तृतीयः पादः। धन्यवादः। धन्यवादः। Now we will have the teaching session. Share button. Access the thumb. Share screen. Vihan अस्ति वा? आं सरस्मि।
अथ पाणिनीयसूत्रपाठे चतुर्थाध्याये चतुर्थः पादः। अथ पाणिनीयसूत्रपाठे चतुर्थाध्याये चतुर्थः पादः। अथ पाणिनीयसूत्रपाठे चतुर्थाध्याये चतुर्थः पादः। प्राग्वहतेष्ठक् प्राग्वहतेष्ठक् तेन दीव्यति खनति जयति जितम्। तेन दीव्यति खनति जयति जितम्। तेन दीव्यति खनति जयति जितम्। संस्कृतम् कुलत्थकोपधादन् कुलत्थकोपधादन् तरति गोपुच्छाट्टै गोपुच्छाट्टै श्रूयते? श्रूयते। सम्प्रति श्रूयते वा? श्रूयते। कुलत्थकोपधादन् मह्यं न श्रूयते। कुलत्थकोपधादन् तरति गोपुच्छाट्टै नौद्व्यचष्टन् चरति आकर्षात् ष्ठल् पर्पादिभ्यष्ठन् श्वगणाट्ठै च वेतनादिभ्यो जीवति वस्नक्रयविक्रयार्थं
वस्नक्रयविक्रयार्थन् आयुधाच्छ च आयुधाच्छ च हरत्युत्सङ्गादिभ्यः हरत्युत्सङ्गादिभ्यः भस्त्रादिभ्यष्टन् भस्त्रादिभ्यष्टन् विभाषा विवधवीवधात् विभाषाविवधवीवधात् अण्कुटिलिकायाः अण्कुटिलिकायाः निर्वृत्तेक्षद्यूतादिभ्यः निर्वृत्तेक्षद्यूतादिभ्यः त्रेऽह्मं नित्यम् त्रेर्मं नित्यम् अपमित्ययाचिताभ्यां कक्कनौ अपमित्ययाचिताभ्यां कक्कनौ संसृष्टे चूर्णादिनिः चूर्णादिनिः लवणाल्लुक् लवणाल्लुक् मुद्गादन् व्यञ्जनैरुपसिक्ते व्यञ्जनैरुपसिक्ते ओजःसहोऽम्भसा वर्तते ओजःसहोऽम्भसा वर्तते तत्प्रत्यनुपूर्वमीपलोमकूलम् तत्प्रत्यनुपूर्वमीपलोमकूलम् परिमुखं च प्रयच्छति गर्ह्यम् प्रयच्छति गर्ह्यम् कुसीदशैकदशात् ष्ठचौ कुसीदशैकादशाष्ठञ्ष्ठचौ उञ्छति रक्षति शब्ददर्दुरं करोति शब्ददर्दुरं करोति पक्षिमत्स्यमृगान् हन्ति पक्षिमत्स्यमृगान् हन्ति परिपन्थं च तिष्ठति परिपन्थं च तिष्ठति माथोत्तरपदपदव्यनुपदं धावति माथोत्तरपदपदव्यनुपदं धावति आक्रन्दाढ्यै च आक्रन्दाढ्यै च पदोत्तरपदं गृह्णाति प्रतिकण्ठार्थललामं च प्रतिकण्ठार्थललामं च धर्मं चरति प्रतिपथमेति ठंश्च समवायान् समवैति परिषदोऽन्यः सेनाया वा संज्ञायां ललाटकुक्कुट्यौ पश्यति संज्ञायां ललाटकुक्कुट्यौ पश्यति तस्य धर्म्यम् तस्य धर्म्यम् अण्महिष्यादिभ्यः
अन्महिष्यादिभ्यः ऋतोञ् ऋतोञ् अवक्रयः अवक्रयः तदस्य पण्यम् तदस्य पण्यम् लवणाठै लवणाठै किसरादिभ्यष्टन् किशरादिभ्यष्टन् शलालुनोऽन्यतरस्याम् शलालुनोऽन्यतरस्याम् शिल्पम् शिल्पम् अनन्यतरस्याम् मड्डुकझर्झरादनन्यतरस्याम् प्रहरणम् परश्वधाट्ठै च परश्वधाट्ठै च शक्तियष्ट्योरीकक् शक्तियष्ट्योरीकक् अस्ति नास्ति दिष्टं मतिः अस्ति नास्ति दिष्टं मतिः शीलम् शीलम् छत्रादिभ्यो नः छत्रादिभ्यो नः कर्माध्ययने वृत्तम् कर्माध्ययने वृत्तम् बह्वच् पूर्वपदार्थै बह्वच् ठञ् इति पाठभेदः ठञ् इति तत्र पुस्तके दत्तम् एकवारं पश्यामि बह्वत् पूर्वपदार्थच् वा तद् वदामि किम् इति हितं भक्षाः तदस्मै दीयते नियुक्तम् श्राणामांसौदनाट्टिठन् भक्तादनन्यतरस्याम् तत्र नियुक्तः अगारान्ताट्ठन् अध्यायिन्यदेशकालात् कठिनान्तप्रस्तारसंस्थानेषु व्यवहरति निकटे वसति आवसताष्ठल् प्राग्हिताद्यत् तद्वहति रथयुगप्रासङ्गम् धुरो यड्ढकौ खः सर्वधुरात् एकदुराल्लुक् च शकटादन् इति पाणिनीयसूत्रपाठे चतुर्थाध्याये चतुर्थः पादस्य प्रथमो भागः इति पाणिनीयसूत्रपाठे चतुर्थाध्याये चतुर्थः पादस्य प्रथमो भागः इति पाणिनीयसूत्रपाठे चतुर्थाध्याये चतुर्थः पादस्य प्रथमो भागः। धन्यवादाः सर्वेभ्यः नमस्काराः। लोकाः समस्ताः सुखिनो भवन्तु। श्वः पुनर्मिलामः। सर्वेभ्यः धन्यवादाः। नमो नमः। राम राम।